महामृत्युञ्जाय नमः, आशुतोषाय नमः, नीलकण्ठाय नमः, भवानी शङ्कराभ्यां नमः। ॐ सुगश्चैकदन्तश्च कपिलो गजकर्णकः शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभिसिद्धार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नाशतेषाम् अमङ्गलम् एषां हृदयस्थो भगवान् मङ्गलाय तनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गृगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धराः तत्र से विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः परिपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। अस्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तं जं नित्यं भजराम शरणं हरिः। सर्वेषु आरम्भकारेषु त्रियस्तभुवनेश्वराः देवादिशन्तु नासिद्धि ब्रह्मेशान जनार्दनः। विश्वेशं माधवं जुञ्जिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये सर्वकार्यार्थसिद्धये पूजन कार्यार्थसिद्धये अभिषेक कार्यार्थसिद्धये निस्ताश्री शाम्ब सदाशिवोपरि। चढ़ा दीजिए सामने हाथ में अक्षत फूल जल दूर्वा एक सुपारी लेकर के संकल्प करेंगे, दक्षिणा रख करके संकल्प करेंगे। सुपारी बड़े वाले कपूर वाले उसमें है, सुपारी निकाल लीजिएगा। हरि ओम। तिथिर्विष्णु तथा वारो नक्षत्रं विष्णुरेव च योगश्चाकरणं चैव सर्वं विष्णुमयं जगत्। जले विष्णु थले विष्णु विष्णु पर्वतमस्तुकी ज्वालामालाकुले विष्णु सर्वं विष्णुमयं जगत्। हरि ओम। ओम विष्णुर विष्णुर विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्य अद्य श्री ब्राह्मणोऽनुदूती पारार्थी श्री श्वेतवाराहकल्पे वैवस्वतमन्त्रेष्टाविंशत्तमे युगे कलियुगे कल्प्रथम चरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्तिक देशे देशान्तर्गत उत्तरप्रदेशे उत्तरप्रदेशान्तर्गत अयोध्यायां जनपदे अयोध्यायां जनपदान्तर्गत अयोध्यायां मण्डले अयोध्यायां मण्डलान्तर्गत अयोध्यायां मण्डलान्तर्गत रामनगर कॉलोनी खालिकापुरवा इत्याख्य प्रसिद्ध नाम ग्रामे स्थाने मोहल्लायाम श्री किशोरी कृपा कुंज इत्याख्य प्रसिद्ध नाम मंदिरे आवाहित देवी देवताः सम्मुखे प्रभुवाद संवत्सराणां मध्ये पिंगल नाम संवत्सरे मासानां मासोत्तमे मासे उत्तम मासे चैत्रमासे शुभे शुक्लपक्षे सौम्यायनं याम्य गोलयोः अथ वसंत ऋतव अद्य चतुर्थे याम तिथव शुक्रवार वासरान्वितायाम रोहिणी नक्षत्रे रोहिणी नक्षत्रांतर्गत आयुष्मान योगे पूर्वार्धे विष्टिकर्णे उत्तरार्धे भवकर्णे मित्र आनंद योगाः वृकराशि स्थिते श्री चंद्रे मेघराशि स्थिते श्री सूर्ये मीन राशि स्थिते श्री देवग्रभ श्री दैत्यग्रभ शेषेषु ग्रहेषु स्वास्वाराशि स्थान इत्सेषु शतस्सु योम ग्रह गुणगण विशेषण विशिष्टायाम शुभ पूर्ण वेलायाम गोत्रः अपना गोत्र अपना नाम, अपना गोत्र अपना नाम आप बोल लीजिए। तत् प्रतिनिध भूतो अहम शशिभूषण शर्मणः। दोनों लोग बोलेगा। मम आत्मनः श्रुति स्मृत पुराणोक्त वेदोक्त पुण्य फल प्राप्त्यर्थम मम आत्मनः श्रुति स्मृत पुराणोक्त वेदोक्त पुण्य फल प्राप्त्यर्थम कायिक वाचिक मानसिक सांसार्गिक च दैहिक दैविक भौतिक त्रैताप निवारण द्वारा आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम कीर्तिलाभ शतबुद्धि शतविद्या शतविवेक सदाचारादि प्राप्त्यर्थम इहि जन्मनि जन्मांतरेव सकल दुरिताप अखिल व्याधि अरिष्टता निवारणार्थ राजद्वारे न्यायालये कार्यालये सर्वत्र यशो विजय लाभादि प्राप्त्यर्थम अप्राप्त लक्ष्म्यायाः प्राप्त्यर्थम प्राप्त लक्ष्म्यायाः चिरकाल शन रक्षणार्थ हेतुत्वेन सकलारिष्ट निवृत्तये दीर्घायुष्य सतता आरोग्यता वाप्तये पूर्वातीत अनेक जन्म संचित अखिल दुष्कृत निवृत्त पुरस्सर ऐहिक आध्यात्मिकादि विविध ताप पाप क्षयार्थम च विशेषतैः श्री किशोरी कृपाकुंज स्थान किशोरी कृपाकुंज स्थान उत्थान प्राप्त्यर्थ जे केचिद विघ्न बाधा निवारणार्थ हेतुत्वेन सर्वारिष्ट निवारणार्थ विशेषतैः मन इप्सित कामनायाः संसिद्ध्यर्थम शशि भूषण गृहे पुत्र रत्न प्राप्त श्री श्याम सदा शिव देवता कृपा प्रसादात् पूर्वक अस्मिन् दिवसे श्री शाम्ब सदा शिव देवताः सन्निध्य प्राप्त्यर्थ चरण कमलेषु अनुराग प्राप्त्यर्थ श्री शाम्ब सदाशिव देवताः कृपा प्रसादात् पूर्वक निर्विघ्नता कार्य सिद्ध्यर्थ गणेश अंबिकयोः वरुणदेवताः दीपस्थदेवताः पूजनम अर्चनम वंदनम तत्रादव शाम्ब सदाशिव रुद्र देवताः सापरिवार देवताः पूजनम अर्चनम वंदनम तत्रादव मधु मिश्रित दुग्ध मधु मिश्रित जल धारा द्वारा रुद्राभिषेक कर्म आदौ यथा लब्धोप उपचारैः। पूजन सामग्री सहिताय पूजनम अर्चनम वंदनम संकल्पम अहम करिष्ये वा कारयिष्ये। भगवान गणेश जी के श्री चरणों में समर्पित कर दें अक्षत फूलो। हरि ओम मा जजग्रतो दूरमुदैति दैवं तदुसुत सतैपैति दूरंगमं ज्योतिखं ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु। अस्तु संकल्पं परिपूर्णस्तु संकल्प सिद्धिरस्तु। अस्तु संकल्पः परिपूर्णः अस्तु संकल्पः परिपूर्णः अस्तु संकल्पः परिपूर्णः। पुनः हाथ में अक्षत फूल लेकर के भगवान विघ्न के हर्ता मंगल के कर्ता रिद्धि सिद्धि के स्वामी भगवान गणेश जी माता गौरी जी का ध्यान करें। हरि ओम मा गणानंद गणपति गुं हवामहे प्रियाणांदवा प्रियपति गुं हवामहे निधीनांदवा निधिपति गुं हवामहे वशो मम आहमजानि गर्भधमा त्वमजासि गर्भधाम अम्बे अंबिकं बालिके नमानयति कश्चन शस्वकः सुभिदृकां काम्पीलवासनीं ॐ भूर्भुवस्सुः श्री गणेशं काभ्यां नमः। ध्यायो ध्यानार्थे अक्षत समर्पयामि। भगवान गणेश जी माता गौरी जी के सामने समर्पित कर दें। पुनः हाथ में अक्षत फूल लेकर भगवान वरुण देवता का ध्यान करें। हरि ओम मातवायामि ब्रह्मणावन्तमास्तदा सहस्ते यजमानो हव्रभिः अहेटमानो वरुणेह बोधर्सगुं समान आयुः प्रमोखीः। ओम भूर्भुवस्सुः अपांपते वरुणाय नमः। ध्यायो ध्यानार्थे अक्षत समर्पयामि। भगवान कलश पे समर्पित कर दें। पुनः हाथ में एक फूल लेकर के भगवान श्री सीताराम जी महाराज श्री कनक बिहारी देवता का ध्यान करें, श्री बालकृष्ण लाल का ध्यान करें। भगवान श्री सीताराम जी महाराज जी का ध्यान करें। ओम रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय श्री सीतायाः पतये नमः। रामो राज्यमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। ओम भूर्भुवस्सुः श्री सीतारामाभ्यां नमः। ध्यायो ध्यानार्थ पुष्पाणि समर्पयामि। भगवान बिहारी जी के पास में चढ़ा दें। पुनः चलिए पुनः हाथ में अक्षत फूल लेकर के भगवान स्कंद देवता कार्तिक भगवान का ध्यान करें। हरि ओम मा ओम यदकंद्रः प्रथमं जायमाना उद्यासमुदातवापुरी खादासेन से पक्षा हिरण्य बाहु उपस्त्यं महि जातं ते अर्वन्न। ओम भूर्भुवस्सुः स्कंदाय नमः खजानाय नमः। ध्यायो ध्यानार्थ पुष्पाणि समर्पयामि। सामने चढ़ा दीजिए। पुनः हाथ में अक्षत फूल लेकर के भगवान श्री नंदीश्वर भगवान का ध्यान करें। भगवान श्री नंदीश्वर महाराज जी का ध्यान करें। हरि ओम मा ओम आयंगौः प्रसक्रमेदसदन्मातरं पुरः पितरं चापन्यस्वः। ओम भूर्भुवस्सुः श्री नंदीश्वराय नमः। एकदंतेन ध्यायोध्यानार्थे अक्षत समर्पयामि। नंदी जी के पास में समर्पित कर दें अक्षत फूल। पुनः हाथ में अक्षत फूल लेकर के भगवान श्री कुबेर जी का ध्यान करें। हरि ओम ओम वयगुं सोम प्रते तव मनस्तनोख प्रतः प्रजावन्तः सचेमहि। ओम भूर्भुवस्सुः कुबेराय नमः धन्दाय नमः कोषाध्यक्षाय नमः धनाध्यक्षाय नमः। ध्यायो ध्यानार्थ पुष्पाणि समर्पयामि। पुनः हाथ में अक्षत फूल लेकर के भगवान श्री वीरभद्र भगवान का ध्यान करें। ओम भद्रं कर्णेभ्यः शृणुयाम देवा भद्रं पश्येम क्षविदराः स्थिरहिरङ्गैतुष्टवाग्गुंसस्तनो विवर्षेमहि देवहितं जदायुः। ओम भूर्भुवस्सुः श्री वीरभद्राय नमः। ध्यायो ध्यानार्थे अक्षत समर्पयामि। समर्पित कर दे अक्षत को सामने। पुनः हाथ में अक्षत फूल लेकर के भगवान नागराज भगवान का ध्यान करें। हरि ओम मा ओम नमोस्तु सर्पेभ्यो जे के च पृथिवी मनुजे अंतरिक्षे जे दिपतेभ्यः सर्पेभ्यो नमः। ओम भूर्भुवस्सुः नागराजाय नमः तक्षकाय नमः कर्कोटाय नमः। ध्यायो ध्यानार्थे आवानार्थे अचुष्पाणि समर्पयामि। भगवान नागराज पे समर्पित कर दें। पुनः हाथ में श्वेत अक्षत फूल लेकर के भगवान श्याम सदाशिव से रुद्र भगवान का ध्यान करें। हरि ओम मा नमस्ते रुद्रमन्यव उतोत इकवे नमः बाहुभ्यां मुदते नमः। ॐ गङ्गातरङ्गरमणीयजटाकलापं गौरे निरन्तरविभूषितवामभागं नारायणप्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथम्। ओम भूर्भुवः श्री श्याम सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। ध्यायो ध्यानार्थी अक्षुष्पाणि समर्पयामि। भगवान श्याम सदाशिव शंकर जी के चढ़ा दे। 4 बार जल से ऐसे सभी को दिखाते हुए 4 बार जल पाद्यार्घाचमन भगवान को समर्पित करें। हरि ओम मा ओम पाद्योः पाद्यम हस्त्योरार्घ्यम मुखे याचमनीयम सर्वांगे स्नान्यं जलं समर्पयामि। आवाहित देवी देवताभ्यो नमः। अतः स्नानम। हरि ओम मा ओम पयः पृथिव्यां पय ओषधीखु पयो दिव्यांतरिक्षे पयोद्धाः पयस्वतिः प्रदिशः सन्तु महजाम्म। ओम विष्णोरराजमसि विष्णोः स्वस्थेस्तो विष्णोः विष्णो ध्रुवोऽसि वैष्णवामसि। ओम भूर्भुवः साम्ब सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। पयः स्नानं समर्पयामि। पयः अस्नानान्ते शुद्धोदक स्नानम एकाचमनि शुद्ध जल से स्नान करामि। ओम आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। श्याम सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। पया स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते हरि ओम मा ओम दाधिक्राभ्यणो आकारिखं जिष्णोरसस्य वाजिनः सुरभिनो मुखाक्प्राण आयुगं खितारिखत। श्याम सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदक स्नानम्। ओम शुद्धाबालः सर्वशुद्धाबालो मणिबालस्त आश्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाज्जामा अवलिप्ता रुद्रा नभो रूपाः पार्जान्याः। श्याम सदाशिवाय नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदक स्नानं समर्पयामि। स्नानं ॐ घृतं मिमक्षे घृतमस्य योनिशिते घृतो घृतमावश्यधामा मादाय स्वाहा कृतं वृखं वक्षहव्याम। श्याम सदाशिवाय नमः। शापरिवाराय नमः। शापरिकराय नमः। घृत स्नानं समर्पयामि। घृत स्नानान्ते शुद्धोदक स्नानम्। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्त आश्विनः श्वेतः श्वेताक्षोरुणस्ते कर्णाज्जामा अबलिप्ता रुद्रा नभो रूपाः पार्जान्याः। शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते अथ मधु स्नानम्। ॐ मद्वातारितायते मधुचरन्त सिन्धवः माधवीर्णः सन्तोषधीः मधुनक्तमुतोखसो मधुमत्पार्थिवरजः मधुद्यौरस्तुना पिता मधुमानो वनस्पतिर्मधुमाओ अस्तसूर्यः माधवीर्गावो। भवन्तु नः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानम्। ॐ आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। श्याम सदाशिवाय नमः। सा परिवाराय नमः। सा परिकराय नमः। शुद्धोदकस्नानं समर्पयामि। शर्करास्नानम्। ॐ अपागुं रसमुदवयस्य गुं सूर्यसन्तगुं समाहितं अपागुं रस्यं योरस्तम्भो गृह्णादं ग्रहाय सिन्द्राय तं दुष्टतमं। श्याम सदाशिवाय नमः। सा परिवाराय नमः। सा परिकराय नमः। अध शर्करास्नानं समर्पयामि। शर्करास्नानान्ते शुद्धोदकस्नानम्। ॐ आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसि। श्याम सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। शुद्धोदकस्नानान्ते कलावा रक्षा सूत्र। हरि ओम। ॐ सुजातो ज्योतिखः सहशर्म परूथम सदपस्वाह वासो अग्ने विश्वरूपगुं संव्यसविभावसु इवाश्वासाः परिवीत आका आत्सश्रियान् भवति जायमानः तं धीरसः कवयो उनन्ति स्वाध्यो मनसा देवयन्तः मनसा काममाकूतिं वाचः सत्यमसीमहि पशो नाम रूपमन्त्रस्य मयि श्रीश्रियताम्यसः। ॐ कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्। ॐ सुजातो ज्योतिखः सहसमपरूधमस्तवस्वः वासो अग्ने विश्वरूपगुं संव्यसविभावसु। ॐ इवाशुवासाः परवीत आगा आत्सौ श्रियान् भवति जायमानः तं धीरसः कवयो उनन्ति शुद्धो मनसः देवयन्तः मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनामरूपमन्त्रस्य मयि श्रीश्रियताम्यसः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रान्ते एकाङ् आचमनीयं जलं समर्पयामि। अधचन्दनं विलेपयामि। चन्दन पीला चन्दन रोली। ॐ तां गन्धर्वाय खनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधि सोमो राजा विद्वानक्षमादमुच्यत गन्धर्वस्त्वा विश्ववसोः परिदधातु विश्वस्य रिष्टे जजमानस्य परिधिर्ष्यग्नरिट मित्रवरुणोत्तरतः परिदधातु ध्रुवेण धर्मणः विश्वस्य रिष्टे जजमानस्य परिधिर्ष्यग्नरिट। चन्दनं विलेपयामि। चन्दनान्ते अलङ्कारार्थे अक्षतान् अक्षत। ॐ अक्षन्नमे मदन्तः प्रिया अधोखता स्तोखत स्वभान्नवो विप्राणाभिष्ठया मतिजो जान्विन्द्रते हरिः अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। अलङ्कारार्थे अक्षतान् समर्पयामि। पुष्पं पुष्मालाम्। ॐ ओषधीः प्रतिमोदधवं पुष्पवतीः प्रसुपरेः अश्वा इव सजद्वरीर्विरुधः पार्ष्णवः। ॐ या ओषधीः पूर्वा जाता देवेभ्यस्तयुगं पुरा मननो बभ्रुणमगुं शतं धामानि सप्त च। पुष्पं पुष्मालां समर्पयामि। पुष्पं पुष्मालान्ते गणपत्यादिदेवताः दूर्वांकुर गणेश जी को दूर्वा चढ़ावें। ॐ काण्डात् काण्डात् पारोर्हन्ते पारुखः पारुखस्परि एवानो दूर्वे प्रतनुसहस्रेण सतेन च दूर्वांकुरान् सुष्टान् मृतान् माङ्गल्यप्रदान् आनीतास्त्वं पूजार्थं गृहाण परमेश्वर। दूर्वांकुरान् समर्पयामि। दूर्वांकुरान्ते बेलपत्राणि बेल का पत्ता सभी जगह। ॐ नमो बिल्मिने च कवचिने च नमो वार्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं चातुधायुधं त्रिजन्मपापसंहारं बिल्वपत्राणि अर्पणं काशीवासनिवासीनां कालभैरव पूजनं कोटिकन्या महादानं बिल्वपत्राणि अर्पणं। बिल्वपत्रान्ते सिन्दूरं विलेपयामि। सिन्दूर। ॐ सिन्धोरिव प्रध्वने सुघनाशो बातप्रमीयः पतयन्ति जहवाः घृतस्य धारा अरुखो नवाजी काष्ठान् भिन्दन्नोर्मिभिः पिन्वमानः सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं। शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यतां। सिन्दूरं विलेपयामि नानाप्रबलद्रव्याणि अबीर्नामकं चूर्णम्। ॐ अहिरिव भोगैः प्रजेति बाहुं जाय हेतिं परिबाधमानः हस्तगनो विषवा वायुना निप्तवान् पमान् पमाग्गुं सम्परिपातु विश्वतः। अबीरं चागुलालं च हरिद्रादिशमन्वितं नानापरमलद्रव्यं गृहाण परमेश्वर। नानापरमलद्रव्याणि समर्पयामि। सुगन्धितैल इत्रं विलेपयामि। इत्र सेण्ट्। हरि ओम। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामुदः। सुगन्धितैल इत्रं ॐ द्रुपदादिवमुच्चानः शिवानस्नातो मलादिव पूतं पवित्रेण वज्यमापः शुद्धयन्तु मैनसः। सुगन्धितैल इत्रं विलेपयामि। इत्रान्ते धूपं दीपं प्राज्वाल्य आवाहित देवी देवताभ्यो नमः। श्रीगणेशम्बिकाभ्यां नमः। अपाम्पते वरुणाय नमः। दीपस्थदेवताभ्यो नमः। शाम्ब सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। अध सुगन्धितैल इत्रं विलेपयामि। इत्रान्ते धूपं प्राज्वाल्य ॐ आवाहित देवी देवताभ्यो नमः। श्री शाम्ब सदाशिवाय नमः। सापरिवाराय नमः। सापरिकराय नमः। अत धूपं प्राज्वाल्य ॐ धूरसिद्धुर्बधोर्वन्तं धूर्बतं यो वशमान् धूर्वतीतं धूर्वायं वायं धूर्वामः देवानामशिवनितमगुं सस्नितमम् अप्रीतमं दुष्टतमं देवाहुत्तमं वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः। आग्रेया सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। धूपम् आग्रापयामि। आवाहित देवी देवताभ्यो नमः। धूपान्ते प्रत्यक्षदीपं प्राज्वाल्य धूपान्ते दीपं धूपान्ते दीपं प्राज्वाल्य ॐ चन्द्रमा अप्सन्तरा सुपर्णो धावते दिवि रयिं पिशङ्गं बहुलं पुरुषप्रियगुं हरिरेति कनिक्रदत अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चाः स्वाहा सूर्यवर्चो ज्योतिर्वर्चाः स्वाहा ज्योतिः सूर्यः सूर्यज्योतिः स्वाहा। शार्जं चावर्तसंयुक्तं मुनिना योजितं मया दीपं गृहाण देवेश। त्रैलोक्यतिमिरापहं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने। त्राहि मां निर्यात् घोरात् दीपोऽस्तु। धूपम् आग्रापयामि। प्रत्यक्षदीपं सन्दर्शयामि। धूपान्ते दीपान्ते जलेन शीतलीकरणं हस्तौ प्रक्षाल्य नैवेद्यं निवेदयामि। हाथ धुल के एक गणेश जी के एक कलश के पास एक यहाँ सामने दिखा करके ॐ नाभ्या आसीदन्तरिक्षगुं शेषणौर्द्यौः श्यामावर्तत पद्भ्यां भूमृदिशः स्रोता तथा लोकान् अकल्पयन्। नैवेद्यं निवेदयामि। पञ्चाचमनीयं जलम्। ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। मध्ये मध्ये पानीयमुत्रापोषणं जलं समर्पयामि। ऋत्फलानि फल ॐ जाः फलनीर्जाय फला अपुष्पाजाश्च पुष्पिणीः। बृहस्पतिप्रशोस्तास्तानो मुञ्चन्त गुंहसः। इदं फलं मया देव स्थापितं पुरतस्तव, तेन मे सफलावाप्तिर्भवे जन्मन् जन्मनि। हृत्फलान् समर्पयामि। फलान्ते एकांग आचमनीयं जलं समर्पयामि। एक फल पीछे भी। फलान्ते एकांग आचमनीयं जलं समर्पयामि। मुखवासार्थे एलालवंशै सफलताम्बूलपत्राणि। हरि ओम। ऊतसमाशूद्रवतस्तुरन्यतः प्रणनवेरनवात प्रगर्धिनः सेनस्ये बद्धजतो अङ्कसं परिदधिक्रव्यण सहोर्जातारित्रतः स्वाहा। मुखवासार्थे एलालंसैः सफलताम्बूलपत्राणि समर्पयामि। आवाहित देवी देवताभ्यो नमः। अथ द्रव्यदक्षिणाम्। ॐ जद्दत्तं जत्पारादानं जत्पूर्तं जाश्च दक्षिणाः तादग्निर्वै सवाकर्माणः स्वदेव्येषु नो दधत। कृतायाः पूजायाः साधुनार्थे द्रव्यदक्षिणां समर्पयामि। आवाहित देवी देवताभ्यो नमः। दक्षिणान्ते हस्तेन परिक्रमाम। ॐ पदे पदेभ्यो परिपूजकेभ्यो सद्यो स्वमेधादिफलं ददाति तां सर्वपापा क्षयहेतुभूतां प्रदक्षिणां ते परितः करोमि। हस्तेन परिक्रमां समर्पयामि। आवाहित देवी देवताभ्यो नमः। हाथ में अक्षत फूल लेकर भगवान गणेश जी, माता गौरी जी, वरुण देवता, श्री शंकर भगवान जी से प्रार्थना करें। हरि ओम। ओम जिजनेन जिज्ञामाया जनता देवास्तानि धर्माणि प्रथमान्य सन्नाते हानाकं महिमानः सचन्द्रयत्र पूर्वे साध्याः शान्तिदेवाः। ओम अरे बंदहु शंभु भवानी के नंदन आनंद कंदन कंद पतिजे। अरे दीनन दायक रे दिव सिद्धि के हे गण नायक मोपे पसीजे। बुद्धि के दाता गजानन आनन, बुद्धि के दाता गजानन आनन, मेरे को बुद्धि सुबुद्धि करीजे। अरे मूसक वाहन छाड़े विनायक, पूजा में आयु के आशीष दीजे। मूसक वाहन छाड़े विनायक, पूजा में आयु के आशीष दीजे। हे वरुणाधिप ध्यान धरो, जग में जल जीवन देवन हारे। अर कीजे कृपा अवनी तल पे पशु, मानव दानव हो ही सुखारे। सिंधु समेत लिए सरिता संग, सिंधु समेत लिए सरिता संग, दिव्य तरंग उमंग समारे। अर जोरी के हाथ कहे आह दास, पधारो यहाँ जलनाथ हमारे। जोरी के हाथ कहे आह दास, पधारो यहाँ जलनाथ हमारे। अरे शीश पे गंगा है, कंठ भुजंग है, कोटि अनंग लजावन वाले। अरे हाथ त्रिशूल है नासक शूल, वही डमरू के बजावने वाले। मृग छाल सुशोभित है कटी पे, मृग छाल सुशोभित है कटी पे, और भक्त की लाज बचावन वाले। शंकर की महिमा है अपार, ये दानी बड़े हैं बड़े भोले भाले। शंकर की महिमा है अपार, ये दानी बड़े हैं बड़े भोले भाले। नाना सुगंध पुष्पाणि यथा कालो भवानी च, पुष्पांजलिर्मया दत्तो गृहाण परमेश्वर। ओम भूर्भुवः आवाहित देवी देवताभ्यो नमः। श्री सीतारामाभ्यां नमः। श्री गणेश अंबिकाभ्यां नमः। अपाम्बरे वरुणाय नमः। साम सदाशिवाय नमः। सा परिवाराय नमः। सापरिकराय नमः। प्रार्थना पूर्वक चरण कमलेषु अनंत कोटि मंत्रपुष्पांजलिं समर्पयामि। नमस्करोमि, प्रणमाम्यहम्। बोले गणेश भगवान की जय, श्री सीताराम जी महाराज की जय, शंकर भगवान की जय, श्री हनुमान जी महाराज की जय। चढ़ा करके प्रणाम करें। दाहिने हाथ में जल ले लें। अनेन कृत अर्चनेन पूजनेन गणपत्यादि देवताः श्याम सदाशिव देवताः पूजनम अर्चनम वंदनम प्रियताम नाम मम। जल गिरा के माथे से लगाएं। ओम सर्वशक्राय नमः। श्री विष्णवे नमः। श्री विष्णवे नमः। अदन्यासो विधेयः। हरि ओम। मानोज्योतिराजौगाध माज्जस्यावरिहतवादर्जगन्यमीमत्तान त्वारिष्टं जगन्यग्ं स्वामी मन्दधातु विश्वै देवास इहमादयन्त। मों प्रतिष्ठ। ओम हृदयाय नमः। ओम अबोधग्निः समिधा जनानां प्रतधीनमिवायति मुखा सम्माजव प्रभायामुजिहानः प्रभानवः शिस्तेन कामक्षः शीर्षे स्वाहा। ॐ मूढानन्दिवो आरात्रिं पृथिव्या वैश्वानर मृत आजातमग्निं मा कविगुं सम्राजमतिथिं जनानां सन्पात्रं जनयन्त देवाः। शिखाय वष्ट। ॐ मर्माणि ते परमाणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। कवचाय हूं। ॐ विश्वादक्षारोदा विश्वादो मुखो विश्वादो बाहुरुदा विश्वाद सपाद सम्भाव्यं धमति सम्पात्रेण्याव भूमि जनयद्देव एकः। नेत्रत्राय वसज। ॐ मानस्तोकित्तनये मान आयुक्यमानो गोघुमानो अस्मे गुरेरिखः मानो वीरान्नुद्रभामिनो वधिर्हविसमन्तः सदमितवा हवामहे। अस्त्राय फट। अथ ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकलपोज्ज्वलाङ्गं प्रसमृगवराभेतिहस्तप्रसन्नं पदमासीनं समन्तास्तुतिममर्गणव्याकृतिं वशानं विश्वाद्यं विश्वबन्धं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। ॐ शाम्ब सदाशिवाय नमः। ध्यायो ध्यानार्थे मनसोपचारित सम्पूजित प्रणत प्रणमाम्यहम्। विजय बाट के बीच में रख ले और थाल पूजन सामग्री किनारे कर दीजिए, किनारे कर दीजिए। चलिए मधु मिला लीजिएगा उसमें। चलिए मधु मिला लीजिएगा। इसको बीच में रखिए, श्रृंगी लीजिए और अभिषेक करें। गलती उसकी नहीं ना है, गलती उसकी नहीं है। वो जा रहा तब पे जाओ किसी से मिल जाओ या तो चलो गुरु जी से नहीं करेंगे। ठीक। चलिए पूजा भैया अभिषेक एक किनारे से किनारे और आरती किनारे कर दीजिए सारी चीज़ें। नीचे उतार के खाली खाली जगह। चलिए श्रृंगी लीजिए, श्रृंगी पकड़िए। हरि ओम मा ओम भुः ओम भुः ओम श्वः ओम श्वः ओम भुः ओम भुः। हरिः ओम मा गणानां तव गणपतिगुं हवामहे प्रियाणां तव प्रियपतिगुं हवामहे निधीनां तव निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधाम त्वमजासि गर्भधाम अम्बे अम्बिक्यम्बालिके नामानयति कश्चन सस्यस्वाकाः शोभिद्रिकां काम्पीलावासनीं गायत्री त्रिष्टुप् जागत्यानुष्टुप् बृहत्षणीः काकपशोचिभिः साम्यान्तु तव द्विपादाश्चातुसपादास्त्रिपादा जाश्च खट्पादाः विछन्दा जाश्च छन्दाः सूचिभिः साम्यन्तु तव सहस्तोमाः सह छन्दस आवृताः सह प्रमारिखायाः सप्तदैव्याः पूर्वे खां पन्थ मनुदृश्याधीरा अन्नबालेभिरे रतियो नारसमिन्नाजग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथै वैति दूरङ्गमञ्ज्योतिखं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपासो मनीखिणो जितने कृणवन्त विदधे खुधीराः जदपूर्वं जक्षमन्तः प्रजाना तान्मे मनः शिवसङ्कल्पमस्तु चित्प्रज्ञानमुत चेतो धृतिज्योतिरन्तरमृतं प्रजासु यस्मान्नरीति किञ्चन कर्म क्रियते तान्मे मनः शिवसङ्कल्पमस्तु जस्मिन् नृचाः श्यामजगुङ्खि जस्मिन् प्रतिष्ठिता रत्नं भव्यवाराः जस्मिंश्चित्तगुं सर्वमोतं प्रजाना तान्मे मनः शिवसङ्कल्पमस्तु सुखाराथिरसवानि जान्नमानुख्यान्नानीयते भीषुभिर्पाजिन इव प्रतिष्ठं जदजिरञ्चाभिष्ठं तान्मे मनः शिवसङ्कल्पमस्तु। हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वातस्पृथवत्यतिष्ठद्दासाङ्गुलां पुरुष एवेदगुं सर्वं जदभूतं यक्षाभाव्यम् उतामृतवश्येशानो जदन्ने नातिरोहति एतावानस्य महिमा तो जायांस्य पुरुषः पादो सभ्यसभूतानि त्रिपादस्य मृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवत पुनः ततो विखवं विक्रामशासन न सने अभि ततो विराजजायत विराजो अधिपुरुषः स जातो। अत्यारिच्याता पश्चात् भूमिमाधोपुराः तस्माज्जन्या सर्वाहूताः शाम्प्रीतां प्रेखाराज्यां पाशोस्ताश्च करे वायव्या नारायण्या ग्राम्याश्चाये तस्माज्जन्या सर्वाहूतारीचाः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्याजुत्तस्माद्दाजायत तस्मात् सवा आजायन्ताजे के चोबायादाताः गावो हजग्निरे तस्मात् जाता आजावायः तां जज्ञं वाराहिका प्रोक्षन् पुरुखं जातमग्राताः तेन देवा आयजन्त साध्यारिकायश्चाजे पुरुखं व्यदधुः कतिधा व्याकल्पायान्न मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्याः कृतः ऊरुतदस्यायदवैश्याः पदभ्याग्शूद्रो अजायत चन्द्रमा मनसो जातचगचोः सूर्यो अजायत श्रोत्रात् वायुश्च प्राणश्च मुखात् दग्निराजायत नाभ्या आसीदन्तरिक्षगुं शेषलौर्द्यौहौ शमवृत्तदा पदभ्यां भूमृतिशाः श्रोतात्तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवज्ञमतन् वसन्तो स्यासीदाज्याङ्घ्रिसमाहितमः शारदाभिः सप्तास्यासन् परिधाय स्त्रीः सप्तासामिधाः कृताः देवज्ञज्ञन्तान्नवान् आवदनान् पुरुषं पाशुं जज्ञेन ज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते हनाकं महिमानः सचन्द्र यत्र पूर्वे साध्याः शान्तिदेवाः अद्व्याः सम्भृताः पृथिव्यैरसाश्चापि स्वकर्मणाः क्षमावत्तताग्रे तस्य तुष्टाभ्युदद्रूपमेति तन् मर्तस्य देवतवामा जानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवरणं तमसः परस्तात् तमेव विद्युत्वात् मृत्युमेति नान्यहं पन्था विदते अनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्तधीरास् तस्मिन् हतस्त्रुभुवनानि विसवा यो देवेभ्या आतपति यो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्म ये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्यां बहोरात्रे पार्श्वे नक्षत्राण्यरूपमस्मिनो व्याप्तम् ईषणं निखाला मुं मैखाला सर्वलोकं मैखाला हरिः ॐ मा आशोः शिशानो वृकभो न भीमो घनघनः क्षोभरचर्कणीनां सङ्क्रन्दनो निमिख एकवीरः शतगुंसेन अजयसाकमिन्द्रः सङ्क्रन्दनेन निमिखेण जिष्णुना जुतकारेण दुश्चवनेन जिष्णुना तदिन्द्रेण जय तत्साधुवं जुधो नर युकुहस्तेन विष्णुना स युकुहस्तैः स निखिङ्गिर्वसि सगुंसृष्टा स युध इन्द्रो गणेन सगुंसिष्ट सोमपाबाहु सदा उग्रधन्वा प्रतहिताभिरस्ताम् बृहस्पते परदीयारथेन रक्षोह मित्रान् अपबाधमानः प्रभञ्जनसेन प्रमीणो जुधा जयन् स्माकमेद्यवितारतानां बलविज्ञा अस्तवीरः प्रवीरः सहस्वान् बाजे सहमान उग्रः अभिवीरो अभिषद्वा सहोज जैत्रमिन्द्ररथमातिष्ठ गोपित गोत्रविदं गोपिदं वज्रबाहुं जयन्तमजमप्रमीणन्तमोजस इमगुं सजाता। भुवा ओम भो हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यां मुदते नमः जाते रुदशिवातनूरघोरा पापकाशिनी तया नस्तन्वासन्तमया गिरिसन्ताभिचाकशीः जामिखुं गिरिसन्तहस्ते विपक्षतवे शिवाङ्कृता तां कुरु माहि पुंसीः पुरुखं जगत शिवेन वचसा त्वां गिरिशक्षबलामशिज्जधानः सर्वमि जगदक्षमगुं सुमना असत अद्यवोचदधिभक्ता प्रथमो दैव्योऽभिखक अही च सर्वाञ्चां भयान्त सर्वाश्च जातगुं धान्यो धराचीः पराशुभ असौ जस्तामरौ अरुण उत बभ्रुः सुमङ्गलः जे चैन गुं रुद्रा अपितो दिक्षुश्रिताः सहस्रशो वैखगुहेट इमहे असोजो वसर्पतिनीलग्रीवो विलोहितः उतैनाङ्गोपा आदृशन्नादृशन्नुदहार्जः सदृष्टो मृजयाति नः नमोऽस्त नीलग्रीवाय सहस्राक्षाय मीढुके अतो जे अस्य स्तवानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वस्तुमुभयोराक्तन्योर्जाम्याजाश्च ते हस्तैखवः पराता भगवो वपाभिजन्धनुः कपर्दिनो विशल्लो वाणवा उत अनेशन्नस्य जा इकव आभूरस्य निखङ्गतिः जाते हेतिरमिदुष्टमहस्ते बभुवते धनुः तयास्मान् विश्वता परिभुजा परिते धन्वनो हेतिरस्मान् विश्वता अतो जा इखुदस्तवारे अस्मन्निधेहितं मा अवतत्यधनुष्टकुं सहस्राक्षाश्च ते खुदे निषेजशाल्यानां मुख शिवो नः सुमना भव नमस्तयायुधाय नातताय तृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्वकं मान उक्षन्तमुतमान उक्षितं मा मानोपधीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वेखुरीरिखः मानो वीरान्नुद्रभामिनो वधिर्हविस्मन्तः सदामि तव हवामहे नमो हिरण्यबाहवीशेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सपिञ्जराय तुखिमते पतीनां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बहुलुषाय व्याधिने नानानां पतये नमो नमो भवस्य हिते जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताय हन्ते वनानां पतये नमो नमो रोहिताय अथपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतयोखदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृत अस्नाय तया धावति शतवानां पतये नमो नमः सहमानाय निव्याधिन अव्याधिनीनां पतये नमो नमो निकङ्गिणे ककुभास्तेनानां पतये नमो नमो निचेरवे परिचरण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणे युकधिमते तस्कराणां पतये नमो नमः श्रीकाभ्यो जिघगुंसदभ्यो मूषणतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरभ्यो विक्रीन्तानां पतये नमो नमः उखड़ि खिड़ि गिरिचराय कुलुञ्चानां पतये नमो नमः युगमद्भ्यो धन्वायिभ्यचवो नमो नम आतनवानेभ्यः प्रतिदधानेभ्यचवो नमो नमो आयसद्यो यशद्चवो नमो नमो वृषद्भ्या विद्युद्भ्यचवो नमो नमः स्वापदभ्यो जागृतभ्यचवो नमो नमः सायानेभ्य आसीनेभ्यचवो नमो नमः धावद्भ्यचवो नमो नमः सभाभ्यः सभापतिभिचवो नमो नमो स्वेभ्यो सपतिभिचवो नमो नम अव्याधिनिभ्यो विविधयन्ति भिचवो नमो नमः उग्राभ्यत्रिगुंहतिभिचवो नमो नमो गणेभ्यो गणपतिभिचवो नमो नमो भ्रातेभ्यो भ्रातपतिभिचवो नमो नमो गृषेभ्यो गृषपतिभिचवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यचवो नमो नमः सेनाभ्यः सेनानिभ्यचवो नमो नमो रथिभ्यो आरथिभ्यचवो नमो नमः क्षत्रिभ्यः संहृतिभ्यचवो नमो नमो महद्भ्यो अर्वकेभ्यचवो नमो नमः नमतछभ्यो रथकारेभ्यचवो नमो नमः। कुलालेभ्यः कर्ममारेभ्य च वो नमो नमो निखादेभ्यः खुञ्चदेभ्य च वो नमो नमो स्वालिभ्यो मृगैभ्य च वो नमो नमः स्वभाभ्यः स्वपतिभ्य च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिपविष्टाय च नमो मिधुष्टमाय चेखुमते च नमो हर्ष्वाय च वामनाय च नमो बृहते च प्रखीयसे च नमो वृधाय च सवृधे च नमो ग्रेयाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च वशन्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मलवाय च पगल्भाय च नमो जघन्याय च बुधन्याय च नमः शोभ्याय च प्रतिसार्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नम ऊर्व्याय च सूर्व्याय च नमः प्रणाय च प्रणसदाय च नमः उद्गुर्मणाय च विघ्नते च नम अखिदते च प्रखिदते च नम इक्यदेव च वो नमो नमो वः किरीकेभ्यो देवानां हृदेभ्यो नमो वृत्केभ्यो नमो वृत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धपदे दरिद्रनीललोहिताम् आसां प्रजानां मेघां पशूनां माभिरमारुं मोचनः किञ्चन ममता इमा रुद्राय तपसे कपर्दिने क्षयधीराय प्रभारामहे मतिः यथा समसदद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मन्ननातुरम्म जाते रुद्रशिवा तनुः शिवा विश्वाहा भेगजी शिवार्ष्या भेगजी तया नो मृजजीवसे परिणो रुद्रहेतिर्वृन्तपरतोय स दुर्मतिरघायोः अवस्थिरामामघमिदुष्टतोकायतनयाय मृदमिदुष्टमशिवतं शिवो नासुमना भव परमे वृक्षयायुधन्निधाय कृतं वासन आचार पिनाका बिभ्रदागहि विकृतविलोहिता नमस्ते अस्तु भगवाजास्ते सहस्रगुणस्पायन्यवन्तुताः सहस्राणि सहस्रसुब्बाहवोस्तव हेतयः तासामीशानुभगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्यां तेखागुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः सितकण्ठाः दिवागुं रुद्रा उपसृताः तेखागुं सहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः सितकण्ठाः सर्व अधाक्षमाचराः तेखागुं सहस्रयोजनेव धन्वानि तन्मसि जेनेख विविधयन्त्रेख पात्रेख पिबतो जनानातेखागुं सहस्रयोजनेव धन्वानि तन्मसि जा एतावान्तश्च भूयगुं सहद्दिशो रुद्राभितिस्थिरे तेखागुं सहस्रयोजनेव धन्वानि तन्मसि जे तीर्थानि पचरन्ति शिखाहस्तानि खङ्गिणः तेखागुं सहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिव्य एकां परसमिखवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोद्दीच्येद्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृजुयन्तु ते यं स्मो यश्च नो द्वयश्च तमेखां जम्भेदमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याम् एखां मन्नमिखवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचिर् दशोद्दीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृजुयन्तु ते यं स्मो यश्च नो द्वयचितमेखां जम्भेदमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याम् एखां मन्नमिखवः तेभ्यो दश प्राची दश दक्षिणा दश प्रतीचिर्दशोद्दीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृजुयन्तु ते यं स्मो यश्च नो द्वयचितां तमेखां जम्भेदमः। हरिः ओम्। ॐ भू ॐ भः ॐ स्वः ॐ भः ॐ भू। हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनूकपिप्रदः प्रजावन्दः सचेमहि एकते रुद्रभागः सहस्राम्बिकया ताञ्जुक्स्वाहैकते रुद्रभाग आकुस्ते पशुः आरुद्रमजमजवन्देवं त्रयम्बकं मा चतानो वस्यस्कृतथाना श्रेयस्कृतथानो व्यवसाय याता भेखजमसि भेखजङ्गवे स्वाय पुरुषाय भेखजम्ब सुखं मेखाय मेख्ये त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृताता त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतिः। आवत तधन्वा पिनाकाब्बसः कृतवासा अहिगुंसन्नः शिवोतिः त्रायुखञ्च मदग्नेः कश्यपस्य त्रायुखं मा देवे कुत्रायुखं तन्नो अस्तु त्रायुखं वा शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामाहिगुंसेः निवर्त्याम्यायुखेनाद्याय प्रजननाय राजपोखाय सुप्रजात्वाय सुवीर्याय विस्महरिः ॐ मां ॐ भू ॐ भ्वा ॐ स्वः ॐ स्वः ॐ भ्वा ॐ भूं उग्रश्च भीमश्च धान्तश्च धोनि चाशाः चाभिगवच विक्षिपः स्वाह अग्निगुं हृदयेन शनिगुं हृदयग्रेण पशुपतिं कृतहृदयेन भवञ्चकना सर्वमतस्यानाभ्य मीशानां मन्युन्ना महादेवमन्तः पार्श्वेनोग्रं देवं वनिष्ठुना वसिष्ठानुः सिंगिनी कोशाभ्यां मा उग्रल्लोहितेन मित्रगुं सौरवर्तेन प्रकृतेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुंऋष्यान्ता पार्श्वे महादेवस्य शिवस्य मनुष्ठो पशुपते पुरी तथा हरिः ॐ ॐ भू ॐ भ्वा ॐ स्वः ॐ स्वः ॐ भ्वा ॐ भू हरिः ॐ महावाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे सुश्च मे जनेन कल्पान्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे शुच मे चितं च म आदित्यं च मे वक्च मे मानश्च मे चक्षुश्च मे श्रोतं च मे दक्षश्च मे बलं च मे जनेन कल्पान्तां मा ॐ प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चितं च म आद्यं च मे वक्च मे मनश्च मे चक्षुश्च मे श्रोतं च मे दक्षश्च मे बलं च मे जतनेन कल्पान्तां मा ओजश्च म सहश्च म आत्मा च मे तनुश्च मे सर्म च मे वर्म च मे ज्ञानि च मे स्तनि च मे परगुंखे च मे शरीराणि च म आयुश्च मे जरा च मे जतनेन कल्पान्तां मा ज्येष्ठं च म आधिपत्यं च मे मनुश्च मे भमश्च मे भमश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे बार्घमा च मे दार्घमा च मे वृद्धं च मे वृद्धि च मे जगनेन कल्पान्तां मा सत्यं च मे श्रद्धं च मे जगच्च मे धनं च मे विषमं च मे मह च मे क्रीडा च मे मोदाश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जनेन कल्पान्तां मा ऋतं च मे मृतं च मे क्ष्मं च मे नमयश्च मे जीवात् च मे दीर्घायुतं च मे नपितरं च मे भयं च मे सुखं च मे सुखाश्च मे सुदिनं च मे जनेन कल्पान्तां मा जनता च मे धरत च मे क्षेम च मे धृतिश्च मे विषमं च मे महच्च मे सविश्च मे जातं च मे सुश्च मे प्रसोश्च मे शिरं च मे लयश्च मे जनेन कल्पान्तां मा सञ्च मे मयश्च मे प्रियं च मे नुकाम च मे काम च मे सौमनश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे मेरा मैं कैसे तुम्हारी शरण छोड़ दूं, तेरी दया पर ये जीवन है मेरा, मैं कैसे तुम्हारी च मे प्रभोच्च मे पूर्णं च मे पूर्तरं च मे कुय्यं च मे क्षितं च मे अन्नं च मे चक्षु च मे जनेन कल्पान्तां मा वितं च मे वेदं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथ्यं च मे हृदिश्च मे हृदिश्च मे कृपतिश्च मे कृपतिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पान्तां मा प्रायाश्च मे जावाश्च मे माघाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णावश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसुराश्च मे जनेन कल्पान्तां मा असमाश्च मे मृत्तिका च मे गिरयश्च मे प्रवताश्च मे शिकताश्च मे वनस्पतियं च मे हिरण्यं च मे श्यामं च मे लोहं च मे सीसं च मे त्रिपुच्च मे जनेन कल्पान्तां मा अग्निश्च म आपश्च मे विरुदश्च म औख्रियश्च मे किष्टपस्याश्च मे कृष्णपस्याश्च मे ग्राम्याश्च मे पसवा अरण्याश्च मे वितं च मे वितिश्च मे भूतं च मे भूतिश्च मे जनेन कल्पान्तां मा वसुश्च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थ च मा एमा च मा इत्या च मे। गतिश्च मे जनेन कल्पान्तां मा अग्निश्च म इन्द्र च मे सोम च म इन्द्र च मे सविता च म इन्द्र च मे सरस्वती च म इन्द्र च मे पूषा च म इन्द्र च मे बृहस्पति च म इन्द्र च मे जनेन कल्पान्तां मा मित्र च म इन्द्र च मे वरुण च म इन्द्र च मे धाता च म इन्द्र च मे तुष्टा च म इन्द्र च मे मरुत च म इन्द्र च मे विश्वे च मे देवा इन्द्र च मे जनेन कल्पान्तां मा मित्र च म इन्द्र च मे वरुण च म इन्द्र च मे धाता च म इन्द्र च मे तुष्टा च म इन्द्र च मे मरुत च म इन्द्र च मे विश्वे च मे देवा इन्द्र च मे जनेन कल्पान्तां मा पृथिवी च म इन्द्र च मे अन्तरिक्ष च म इन्द्र च मे द्यौश्च म इन्द्र च मे समाश्च म इन्द्र च मे नक्षत्राणि च म इन्द्र च मे दिशश्च म इन्द्र च मे जनेन कल्पान्तां मा अगुंसु च मे रश्मिश्च मे दाभ्याश्च मे धिपतिश्च मे उपागुंसश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रस्थानश्च मे सुकरश्च मे मन्थिश्च मे जनेन कल्पान्तां मा अग्रण्याश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे इन्द्राग्न्याश्च मे महावैश्वदेवश्च मे मृतीयश्च मे निष्खल्वाश्च मे सवित्राश्च मे सारस्वत्यश्च मे पत्नीवातश्च मे हर्योजनश्च मे जनेन कल्पान्तां मासुश्च मे चस्माश्च मे वायव्याञ्च मे द्रोणकलश्च मे ग्रावाणश्च मे दीर्घवणिश्च म पूतवृतं च म आदिवनीयश्च मे वृद्धिश्च मे वृद्धिश्च मे स्वगाकारश्च मे जनेन कल्पान्तां मासुश्च मे चस्माश्च मे वायव्याञ्च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिग्वणिश्च मे पूतवृतं च म आदिवनीयश्च मे वृद्धश्च मे वृद्धश्च मे स्वगाकारश्च मे जनेन कल्पान्तां मा अग्निश्च मे घर्मश्च मे अर्घश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवीश्च मे दितिश्च मे दितिश्च मे द्यौश्च मे अङ्गुलयः शक्रयो दिशश्च मे जनेन कल्पान्तां मा अगुंसश्च मे रश्मिश्च मे दाभ्याश्च मे धिपतिश्च मे उपागुंसश्च मे जन्तरजाम्याश्च मे ऐन्द्रावायव्याश्च मे मैत्रावरुणश्च मे आश्विनश्च मे शुक्रश्च मे मन्थिश्च मे जनेन कल्पान्तां मा व्रतञ्च मारितश्च मे तपश्च मे संवत्सरश्च मे अहोरात्रि उरवृष्टिभ्य बृहद्रथन्तरिश्च मे जनेन कल्पान्तां मा एकश्च मे त्रिशश्च मे त्रिशश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश मे पञ्चदश मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशतिः च मे एकविंशतिः च मे त्रयोविंशतिः च मे त्रयोविंशतिः च मे पञ्चविंशतिः च मे पञ्चविंशतिः च मे सप्तविंशतिः च मे सप्तविंशतिः च मे नवविंशतिः च मे नवविंशतिः च मे एकत्रिंशत् च मे एकत्रिंशत् च मे त्रयस्त्रिंशत् च मे जनेन कल्पान्तां मा चतुश्च मे ष्टुश्च मे ष्टुश्च मे द्वादश मे द्वादश मे खोटश्च मे खोटश्च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जनेन कल्पान्तां मा त्रिविश्च मे त्रिविश्च मे द्वितीयवाचश्च मे द्वितीयो हि च मे पञ्चविश्च मे पञ्चविश्च मे त्रिवशा च मे त्र्यवाचश्च मे त्र्यो हि च मे जनेन कल्पान्तां मा खष्टवाचश्च मे खष्टो हि च म उक्षाच्च मे ऋङ्वाच्च मे निङ्वाच्च मे धेनुश्च मे जनेन कल्पान्तां मा वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा हेन मुग्धाय स्वाहा मुग्धाय बैनगुंसिनाय स्वाहा बैनगुंसिनाय अन्त्यानाय स्वाहा अन्त्यानाय भुवनाय स्वाहा भुवनस्पतये स्वाहा आधिपतये स्वाहा प्रजापतये स्वाहा यन्ते राजन्तश्च मन ऊर्जे विष्ठित्वं प्रजानां ताधिपत्याय आयुर्जनेन कल्पान्तां प्राणो जग्नेन कल्पान्तां चक्षुर्जग्नेन कल्पान्तां गुंस्रोतं जग्नेन कल्पान्तां वाग्जग्नेन कल्पान्तां मनोजनेन कल्पान्तां जिद्र्योजनेन कल्पान्तां मा अस्मूचरिच ऋक च साम च बृहद्रतन्तरं च स्वदेवा अघन्मामृत अभुं प्रजापतेः प्रजा अभुं वेच स्वाहा। हरिः ओम। ओम भू ओम भुवः ओम स्वः। ॐ स्वः ॐ भुवः ॐ भू हरिः ॐ मारीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये श्याम प्राणं प्रपद्ये चक्षुः श्रोतं प्रपद्ये वागोजः सहोजो मयि प्राणापानो यन्मे छिद्रं चक्षुषो हृदस्य मनसो वातृणं बृहस्पतिर्मे दधातु सन्नो भवत भुवनस्य पतिः भूर्भुवः स्वः। कयानुसरा अभूदूति सदा वृथा सखा कया सचष्टया वृथा कृत्यो सुत्यो मदानां मदन्दसः दृणाद्यचारु जिह्वसु अभिखुड़ा सखीनां मविता जननां शतं भूयस्त्वभिः कयत्तन्ना उद्या विप्रमन्दसे बृखन्न कयास्तोत्रिभ्य आभर इंद्रो विश्वस्य राजति सन्नो अस्तुपदे संचतुष्पदे सन्नो मित्रः संवरुणः सन्नो भवति जाम सन्न इंद्रो बृहस्पतिः सन्नो विश्वरुक्रमः सन्नो वाता पवताग्ं सन्नस्तपात सूर्यः सन्नः कनिक्रन्ददेवः पर्जन्यो अभिवर्कतो अहानि सम्भवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामवोभिः सन्न इन्द्रावरुण रातहव्यासन्द्र इन्द्रापूखारा वाजसातो समिन्द्रा सोमा सुविताः। सन्नो देवीरभिष्टय आपो भवन्त पीतये संयोरभित्रवन्तु नः। ॐ हरि ओम हानि संभवन्तु नः सगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवता मोभि सन्न इन्द्रावरुणा रातहव्या सन्न इन्द्रापूखाळा वाजसातो समिन्द्रा सोमा सुविताः सन्नो देवीरविष्टय आपो भवन्तु पीतये संयोर्विस्रवन्तु नः। स्यौना पृथिवीनो भवानि चरान्निवेशनी चक्षाणः शर्म सप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चिक्षिज्जुब्बः शिवतमोरसितस्य वाजयते हनः उस्तेरेव मातरः तस्म अरङ्गमामवो यक्षक्षयाय जन्म आपो जन यथा चनः द्यौः शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगुं महामृष्यामचुस्सर्वाण्यभूतानि समीक्षां मामृष्याचुस्सर्वाण्यभूतानि समीक्षामहे धृते दृगुं महाजोषेन सन्दृशे जिव्या संजोषे सन्दृशे जिव्या सम्भा नमस्ते हर्षे शोचखे नमस्ते स्वाचखे अन्नास्ते स्मत्पन्तु हेतयः पावको अस्मभिगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते अस्मयतवै नमस्ते भगवन्यतः स्वसमीहसे यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रयान आप औषधयः सन्तु सन्तु ज्योष्माद्वयश्च वयं स्मः। ॐ तच्छुरदेव हिदं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पप्रवाम शरदः शतं दीनाः श्याम शरदा शतं भूया च शरदा शतात। हरिः ओम्। ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहत्स्वामरुदः पृष्णमातरः शुभं जपानो विदधे कुजगमयः अग्निजिह्वा मनवः शूरचक्षसोऽपि नो देवा अवसागमन्निहम् भद्रां कर्णेभ्यः शृणुयाम देवा भद्रं पश्येम क्षाभिजत्राः पयः पृथिव्यां पय औषधीषु पयो दिव्यान्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु महिजाम्मा। ॐ विष्णोरराटमसि विष्णोस्पस्तेस्तो विष्णोः सूर्यस्य विष्णो ध्रुवोऽसि वैष्णवामसि विश्ववेतवा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता बसवो देवता रुद्रा देवता या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिरिन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनादि भवे भवस्य मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः, कलविक्रीडाय नमो, बलविक्रीडाय नमो, बलाय नमो, बलप्रमथनाय नमः, सर्वभूतानमनाय नमो, मनोन्मनाय नमः। अघोरेभ्योऽघोरेभ्यः घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तरुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो। ओम शिवो नाम शिवोदितिस्ते नामस्ते अस्तु माहि पुंसेः निवर्त्याम्यायुखेनाद्याय प्रजननाय राजपोखाय सुप्रजास्त्वाय सुबीजाय विश्वानि देव सवितुदूरितानि पराशुव यद्वदन्तन्न आशु। ओम द्यौः शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वै देवाः शान्तिब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम सर्वेषां वा एकवेदानां गुणरसो येषां सर्वेषां मयमनमेतद्वेदानां गुणरसेनाभिकिञ्चति। हरिः ओम। शान्तिः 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 सुशान्तिर्भवतु सर्वाहरिष्ट शान्तिर्भवतु। यदक्षप्रभ्रष्टा मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। ओम भूर्भुवस्सुः सदाशिवाय नमः, सपरिवाराय नमः, सपरिकराय नमः। अनेन रुद्राभिषेक कर्मणः श्री भवानी शंकर महारुद्रः प्रियतां न मम। ओम शाम्ब सदाशिव अर्पण मस्तु। ओम शाम्ब सदाशिवाय नमः।